शिव उवाच। देवि त्वम् भक्तसुलभे सर्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थम् उपायम् ब्रूहि यत्नतः। देव्युवाच। शृणु देव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम्। मया तवैव स्नेहेनाप्यम् वा स्तुतिः प्रकाश्यते। ॐ अस्य श्रीदुर्गासप्तश्लोकी स्तोत्रमन्त्रस्य नारायण ऋषिः, अनुष्टुप् छन्दः, श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः। श्रीदुर्गा प्रीत्यर्थम् सप्तश्लोकी दुर्गा पाठे विनियोगः। ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभाम् ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते। शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तु ते। रोगानशेषानपहंसि तुष्टारुष्टा तु कामान् सकलानभीष्टान्। त्वामाश्रितानाम् न विपन्नराणाम् त्वामाश्रिताख्याश्रयताम् प्रयान्ति। सर्वाबाधा प्रशमनम् त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्। ॐ अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, चामुण्डा देवता, अङ्गन्यासोक्तमातरो बीजम्, दिग्बन्धदेवतास्तत्त्वम्, श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच। ॐ यद्गुह्यम् परमम् लोके सर्वरक्षाकरम् नृणाम् यन्न कस्यचिदाख्यातम् तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमम् विप्र सर्वभूतोपकारकम् देव्यास्तु कवचम् पुण्यम् तच्छृणुष्व महामुने। प्रथमम् शैलपुत्री च द्वितीयम् ब्रह्मचारिणी तृतीयम् चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमम् स्कन्दमातेति षष्ठम् कात्यायनीति च सप्तमम् कालरात्रीति महागौरीति चाष्टमम् नवमम् सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयात्ताः शरणम् गताः। न तेषाम् जायते किञ्चिदशुभम् रणसङ्कटे नापदम् तस्य पश्यामि शोकदुःखभयम् न हि। यैस्तु भक्त्या स्मृता नूनम् तेषाम् वृद्धिः प्रजायते। ये त्वाम् स्मरन्ति देवेशि रक्षसे तान्न संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः। शङ्खम् चक्रम् गदाम् शक्तिम् हलम् च मुसलायुधम् खेटकम् तोमरम् चैव परशुम् पाशमेव च कुन्तायुधम् त्रिशूलम् च शार्ङ्गमायुधमुत्तमम्। दैत्यानाम् देहनाशाय भक्तानामभयाय च। भारयन्त्यायुधानीत्थम् देवानाम् च हिताय वै। नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि। त्राहि माम् देवि दुष्प्रेक्ष्ये शत्रूणाम् भयवर्धिनि। प्राच्याम् रक्षतु मामैन्द्री आग्नेय्यामग्निदेवता। दक्षिणेव तु वाराही नैऋत्याम् खड्गधारिणी। प्रतीच्याम् वारुणी रक्षेत् वायव्याम् मृगवाहिनी। उदीच्याम् पातु कौमारी ऐशान्याम् शूलधारिणी। ऊर्ध्वम् ब्रह्माणि मे रक्षेदधस्ताद्वैष्णवी तथा। एवम् दश दिशो रक्षेच्चामुण्डा शववाहना। जया मे जाग्रतः पातु विजया पातु पृष्ठतः। अजिता वामपार्श्वे तु दक्षिणे चापराजिता। शिखामुद्योतिनी रक्षेदुमामूर्ध्नि व्यवस्थिता। मालाधरी ललाटे च भ्रुवौ रक्षेद्यशस्विनी। त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके। शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी। कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी। नासिकायाम् सुगन्धा च उत्तरोष्ठे च चर्चिका। अधरे चामृतकला जिह्वायाम् च सरस्वती। दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका। खण्डिकाम् चित्रखण्डा च महामाया च तालुके। कामाक्षी चिबुकम् रक्षेद्वातम् मे सर्वमङ्गला। ग्रीवायाम् भद्रकाली च पृष्ठवंशे धनुर्धरी। नीलग्रीवा बहिः कण्ठे नालिकाम् नलकूबरी। स्कन्धयोः खड्गिनी रक्षेद्बाहू मे वज्रधारिणी। हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीषु च। नखाञ्छूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी। स्तनौ रक्षेन्महादेवी मनःशोकविनाशिनी। हृदये ललिता देवी उदरे शूलधारिणी। नाभौ च कामिनी रक्षेत् गुह्यम् गुह्येश्वरी तथा। पूतना कामिका मेढ्रम् गुदे महिषवाहिनी। कट्याम् भगवती रक्षेज्जानुनी विन्ध्यवासिनी। जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी। गुल्फयोर्नारसिंही च पादपृष्ठे तु तैजसी। पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी। नखान् दंष्ट्राकराली च केशांश्चैवोर्ध्वकेशिनी। रोमकूपेषु कौबेरी त्वचम् वागीश्वरी तथा। रक्तमज्जावसा मांसान्यस्थिमेदांसि पार्वती। अन्त्राणि कालरात्रिश्च पित्तम् च मुकुटेश्वरी। पद्मावती पद्मकोशे कफे चूडामणिस्तथा। ज्वालामुखी नखज्वालामभेद्या सर्वसन्धिषु। शुक्रम् ब्रह्माणि मे रक्षेच्छायाम् छत्रेश्वरी तथा। अहङ्कारम् मनोबुद्धिम् रक्षेन्मे धर्मधारिणी। प्राणापानौ तथा व्यानमुदानम् च समानकम्। वज्रहस्ता च मे रक्षेत् प्राणम् कल्याणशोभना। रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी। सत्त्वम् रजस्तमश्चैव रक्षेन्नारायणी सदा। आयु रक्षतु वाराही धर्मम् रक्षतु वैष्णवी। यशः कीर्तिम् च लक्ष्मीम् च धनम् विद्याम् च चक्रिणी। गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके। पुत्रान् रक्षेन्महालक्ष्मीर्भार्याम् रक्षतु भैरवी। पन्थानम् सुपथा रक्षेन्मार्गम् क्षेमकरी तथा। राजद्वारे महालक्ष्मीर्विजया सर्वतस्थिता। रक्षाहीनम् तु यत्स्थानम् वर्जितम् कवचेन तु। तत्सर्वम् रक्ष मे देवि जयन्ती पापनाशिनी। पदमेकम् न गच्छेत्तु यदीच्छेच्छुभमात्मनः। कवचेनावृतो नित्यम् यत्र यत्रैव गच्छति। तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः। यम् यम् चिन्तयते कामम् तम् तम् प्राप्नोति निश्चितम्। परमैश्वर्यमतुलम् प्राप्स्यते भूतले पुमान्। निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान्। इदम् तु देव्याः कवचम् देवानामपि दुर्लभम्। यः पठेत् प्रयतो नित्यम् त्रिसन्ध्यम् श्रद्धयान्वितः। दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः। जीवेद्वर्षशतम् साग्रमपमृत्युविवर्जितः। नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः। स्थावरम् जङ्गमम् चैव कृत्रिमम् चापि यद्विषम्। अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले। भूतराः खेचराश्चैव जलजाश्चोपदेशिकाः। सहजाकुलजा माला डाकिनी शाकिनी तथा। अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः। ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः। ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः। नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते। मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरम् परम्। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। जपेत् सप्तशतीम् चण्डीम् कृत्वा तु कवचम् पुरा। यावद्भूमण्डलम् धत्ते सशैलवनकाननम्। तावत्तिष्ठति मेदिन्याम् सन्ततिः पुत्रपौत्रिकी। देहान्ते परमम् स्थानम् यत्सुरैरपि दुर्लभम्। प्राप्नोति पुरुषो नित्यम् महामाया प्रसादतः। लभते परमम् रूपम् शिवेन सह मोदते। अस्य श्री अर्गला स्तोत्र महामन्त्रस्य विष्णुर्ऋषिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। ॐ जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। जय त्वम् देवि चामुण्डे जय भूतार्तिहारिणि जय सर्वगते देवि कालरात्रि नमोऽस्तु ते। मधुकैटभविद्रापि विधातृवरदे नमः। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। महिषासुरनिर्नाशि भक्तानाम् सुखदे नमः। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। रक्तबीजवधे देवि चण्डमुण्डविनाशिनि। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनि। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। वन्दिताङ्घ्रियुगे देवि सर्वसौभाग्यदायिनि। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनि। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। सुवध्यो भक्तिपूर्वम् त्वाम् चण्डिके व्याधिनाशिनि। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। चण्डिके सततम् ये त्वामर्चयन्तीह भक्तितः। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। देहि सौभाग्यमारोग्यम् देहि मे परमम् सुखम्। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। विधेहि द्विषताम् नाशम् विधेहि बलमुच्चकैः। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। विधेहि देवि कल्याणम् विधेहि परमाम् श्रियम्। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। सुरासुरशिरो रत्ननिघृष्टचरणेऽम्बिके। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। विद्यावन्तम् यशस्वन्तम् लक्ष्मीवन्तम् जनम् कुरु। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। चतुर्भुजे चतुर्वक्त्रसंस्तुते परमेश्वरि। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। कृष्णेन संस्तुते देवि शश्वद्भक्त्या सदाम्बिके। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। हिमाचलसुतानाथ संस्तुते परमेश्वरि। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। इन्द्राणीपति सद्भाव पूजिते परमेश्वरी। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। देवि प्रचण्डदोर्दण्ड दैत्यदर्प विनाशिनी। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। देवि भक्तजनोद्दाम दत्तानन्दोदयेऽम्बिके। रूपम् देहि जयम् देहि यशो देहि द्विषो जहि। पत्नीम् मनोरमाम् देहि मनोवृत्तानुसारिणीम्। तारिणीम् दुर्गसंसारसागरस्य कुलोद्भवाम्। इदम् स्तोत्रम् पठित्वा तु महास्तोत्रम् पठेन्नरः। स तु सप्तशती सङ्ख्या परमाप्नोति सम्पदाम्। ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप् छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थम् सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमः चण्डिकायै। मार्कण्डेय उवाच। ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्थधारिणे। सर्वमेतद्विजानीयान् मन्त्राणामभिकीलकम्। सोऽपि क्षेममवाप्नोति सततम् जाप्य तत्परः। सिद्ध्यन्तुच्चाटनादीनि वस्तूनि सकलान्यपि। एतेन स्तुवताम् देवि स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो नौषधम् तत्र न किञ्चिदपि विद्यते। विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम्। समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमाम् हरः। कृत्वा निमन्त्रयामास सर्वमेवमिदम् शुभम्। स्तोत्रम् वै चण्डिकायास्तु तच्च गुप्तम् चकारसः। समाप्तिर्न च पुण्यस्य ताम् यथावन्नियन्त्रणाम्। सोऽपि क्षेममवाप्नोति सर्वमेवम् न संशयः। कृष्णायाम् वा चतुर्दश्यामष्टम्याम् वा समाहितः। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थम् रूपेण कीलेन महादेवेन कीलितम्। यो निष्कीलाम् विधायैनाम् नित्यम् जपति संस्फुटम्। स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः। न चैवाप्यटतस्तस्य भयम् क्वापीह जायते। नापमृत्युवशम् याति मृतो मोक्षमवाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति। ततो ज्ञात्वैव सम्पन्नमिदम् प्रारभ्यते बुधैः। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने। तत्सर्वम् तत्प्रसादेन तेन जाप्यमिदम् शुभम्। शनैस्तु जाप्यमानेऽस्मिन् स्तोत्रे सम्पतिरुच्चकैः। भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यम् यत्प्रसादेन सौभाग्यारोग्यसम्पदः। शत्रुहानिः परो मोक्षस्तूयते सा न किम् जनैः। ॐ ॐ रात्रीति सूक्तस्य कुशिक ऋषिः गायत्री छन्दः रात्रिर्देवता श्रीजगदम्बा प्रीत्यर्थे जपे विनियोगः। ॐ रात्री व्यख्यदायति पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोऽधित ओर्वप्रा अमर्त्या निवतो देव्यू उद्वताः ज्योतिषा बाधते तमाः निरुस्वसा आरमस्कृतोषसम् देव्यायति अपेदुहासते तमाः सा नो अद्ययस्या वयम् नितेयामन्न विक्ष्महि वृक्षेण वसतिम् वयाः निग्रामासो अभिक्षत निपद्वन्तो निपक्षिणाः निश्येनासश्चिदर्थिनाः यावया वृक्या अमृकम् यवयस्तेन मूर्म्ये अथानः सुतरा भव उपमापेऽपि शत्तमः कृष्णम् व्यक्तमस्थिता उषर्णेव यातय उपदेका इवाकरम् वृणीष्व दुहितर्दिवः रात्रिस्तोमम् न जिज्ञुषे। ॐ विश्वेश्वरीम् जगद्धात्रीम् स्थितिसंहारकारिणीम्। निद्राम् भगवतीम् विष्णोरतुलाम् तेजसः प्रभुः। ब्रह्मोवाच त्वम् स्वाहा त्वम् स्वधा त्वम् हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सन्ध्या सावित्री त्वम् देवि जननी परा त्वयैतद्धार्यते विश्वम् त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमत्स्यम् ते च सर्वदा। विसृष्टौ सृष्टिरूपा त्वम् स्थितिरूपा च पालने तथा संहृतिरूपाम् ते जगतोऽस्य जगन्मये। महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी। प्रकृतिस्त्वम् च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा। त्वम् श्रीस्त्वमीश्वरी त्वम् ह्रीस्त्वम् बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वम् शान्तिः क्षान्तिरेव च। खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुशुण्डी परिघायुधा। सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणाम् परमा त्वमेव परमेश्वरी। यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वम् किम् स्तूयसे तदा। यया त्वया जगत्सृष्टा जगत्पात्यत्यो जगत् सोऽपि निद्रावशम् नीतः कस्त्वाम् स्तोतुमिहेश्वरः। विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वाम् कस्तोतुम् शक्तिमान् भवेत्। सा त्वमित्थम् प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ। प्रबोधम् च जगत्स्वामी नीयतामच्युतो लघु बोधशक्तियतामस्य हन्तुमेतौ महासुरौ। ॐ सर्वे वै देवा देवीमुपतस्थुः कासि त्वम् महादेवीति सा ब्रवीत्। अहम् ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकम् जगत् शून्यम् चाशून्यम् च अहमानन्दानानन्दौ। अहम् विज्ञानाविज्ञाने अहम् ब्रह्मा ब्रह्मणि वेदितव्ये। अहम् पञ्चभूतान्यपञ्चभूतानि अहमखिलम् जगत् वेदोऽहमवेदोऽहम् विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वम् च तिर्यक्षाहम्। अहम् रुद्रेभिर्वसुभिश्च रामि अहमादित्यैरुत विश्वदेवैः। अहम् मित्रावरुणावुभौ बिभर्मि अहमिन्द्राग्नि अहमश्विनावुभौ। अहम् सोमम् त्वष्टारम् पूषणम् भगम् दधामि। अहम् विष्णुमुरुक्रमम् ब्रह्माणमुत प्रजापतिम् दधामि। अहम् दधामि द्रविणम् हविष्मते सुप्राव्ये यजमानाय सुन्वते। अहम् राष्ट्री सङ्गमनी वसूनाम् चिकुदुषी प्रथमा यज्ञियानाम्। अहम् सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे। य एवम् वेद स दैवीम् सम्पदमाप्नोति। ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततम् नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मदाम्। तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु दुष्टाम् दुर्गाम् देवीम् शरणम् प्रपद्यामहे सुरान्नाशयित्र्यै ते नमः। देवीम् वाचमजनयन्त देवास्ताम् विश्वरूपाः पशवो वदन्ति। सा नो मन्द्रेशमूर्जम् दुहाना धेनुर्वागस्मानुपसुष्टुतैतु। कालरात्री ब्रह्मस्तुताम् वैष्णवीम् स्कन्दमातरम् सरस्वतीमदितिम् दक्षदुहितरम् नमामः पावनाम् शिवाम्। महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। अदितिर्ह्यजनिष्ठदक्षया दुहिता तव आम् देवा अन्वजायन्त भद्रा अमृतबन्धवः। कामो योनिः कमला वज्रपाणिः गुहाहसा मातरिष्वाभ्रमिन्द्रः पुनर्गुहा सकला मायया च। उरूच्यैषा विश्वमातादिविद्योम्। एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स शोकं तरति। नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः। सैषाष्टौ वसवः सैषैकादश रुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपा असोमपाश्च सैषा यातु धाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्त्वरजस्तमांसि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्रज्योतींषि कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यम्। पापापहारिणीम् देवीम् भुक्तिमुक्तिप्रदायिनीम् अनन्ताम् विजयाम् शुद्धाम् शरण्याम् शिवदाम् शिवाम्। वियदीकारसंयुक्तम् वीतिहोत्रसमन्वितम् अर्धेन्दुरसितम् देव्या बीजम् सर्वार्थसाधकम्। एवमेकाक्षरम् ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः। वाङ्माया ब्रह्मसूस्तस्मात् षष्ठम् वक्त्रसमन्वितम्। सूर्यो वामश्रोत्रबिन्दुसंयुक्तष्टात् तृतीयकः नारायणेन सम्मिश्रो वायुश्चाधरयुक्ततः विच्चेन वार्णकोर्णस्यान्महदानन्ददायकः। हृत्पुण्डरीकमध्यस्थाम् प्रातः सूर्यसमप्रभाम् पाशाङ्कुशधराम् सौम्याम् वरदाभयहस्तकाम् त्रिनेत्राम् रक्तवसनाम् भक्तकामदुघाम् भजे। नमामि त्वाम् महादेवीम् महाभयविनाशिनीम् महादुर्गप्रशमनीम् महाकारुण्यरूपिणीम्। यस्या स्वरूपम् ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया। यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता। यस्या लक्ष्यम् नोपलक्ष्यते तस्मादुच्यते अलक्ष्या। यस्या जननम् नोपलभ्यते तस्मादुच्यते अजा। एकैव सर्वत्र वर्तते तस्मादुच्यते एका। एकैव विश्वरूपिणी तस्मादुच्यते नैका। अत एवोच्यते अज्ञेयानन्ता लक्ष्या जैका नैकेति। मन्त्राणाम् मातृका देवी शब्दानाम् ज्ञानरूपिणी ज्ञानानाम् चिन्मयातीता शून्यानाम् शून्यसाक्षिणी। यस्याः परतरम् नास्ति सैषा दुर्गा प्रकीर्तिता। ताम् दुर्गाम् दुर्गमाम् देवीम् दुराचारविघातिनीम् नमामि भवभीतोऽहम् संसारार्णवतारिणीम्। इदमथर्वशीर्षम् योधीते स पञ्चार्थवशीर्षजपफलमाप्नोति। इदमथर्वशीर्षमज्ञात्वा योऽर्चाम् स्थापयति शतलक्षम् प्रजप्वापि सोऽर्चा सिद्धिम् न विन्दति। शतमष्टोत्तरम् चास्य पुरश्चर्या विधिस्मृतः दशवारम् पठेद्यस्तु सद्यः पापैः प्रमुच्यते। महादुर्गाणि तरति महादेव्याः प्रसादतः सायमधीयानो दिवसकृतम् पापम् नाशयति। प्रातरधीयानो रात्रिकृतम् पापम् नाशयति। सायम् प्रातः प्रयुञ्जानो अपापो भवति। निशीथे तुरीयसन्ध्यायाम् जप्त्वा वाक्सिद्धिर्भवति। नूतनायाम् प्रतिमायाम् जप्त्वा देवता सान्निध्यम् भवति। प्राणप्रतिष्ठायाम् जप्त्वा प्राणानाम् प्रतिष्ठा भवति। भौमाश्विन्याम् महादेवी सन्निधौ जप्त्वा महामृत्युम् तरति। स महामृत्युम् तरति य एवम् वेद इत्युपनिषत्। नमो देव्यै महादेव्यै शिवायै सततम् नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम्। रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः। ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततम् नमः। कल्याण्यै प्रणताम् वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः। नैऋत्यै भूभृताम् लक्ष्मी शर्वाण्यै ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततम् नमः। अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्यभिधीयते। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगत्। नमस्तस्यै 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 नमो नमः। स्तुता सुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता। करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। या साम्प्रतं चोद्धत दैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते। या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ॐ अस्य श्रीसप्तशती रहस्यत्रयस्य नारायण ऋषिः अनुष्टुप् छन्दः महाकाली महालक्ष्मी महासरस्वत्यो देवता। यथोक्तफलावाप्त्यर्थं जपे विनियोगः। राजोवाच भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः। एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि। आराध्यं यन्मया देव्या स्वरूपं येन च द्विज। विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। ऋषिरुवाच इदं रहस्यं परममनाख्येयं प्रचक्षते। भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिप। सर्वस्याद्या महालक्ष्मी त्रिगुणा परमेश्वरी। लक्ष्या लक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता। मातुलिङ्गम् गदाम् खेटम् पानपात्रम् च बिभ्रती। नागम् लिङ्गम् च योनिम् च बिभ्रती नृपमूर्धनि। तप्तकाञ्चनवर्णाभा तप्तकाञ्चनभूषणा। शून्यम् तदखिलम् स्वेन पूरयामास तेजसा। शून्यम् तदखिलम् लोकम् विलोक्य परमेश्वरी। बभार परमम् रूपम् तमसा केवलेन हि। सा भिन्नाञ्जनसङ्काशा दंष्ट्राङ्कितवरानना विशाललोचना नारी बभूव तनुमध्यमा। खड्गपात्रशिरःखेटैरलङ्कृतचतुर्भुजा कबन्धहारम् शिरसा बिभ्राणा हि शिरःस्रजम्। सा प्रोवाच महालक्ष्मीम् तामसी प्रमदोत्तमा। नाम कर्म च मे मातर्देहि तुभ्यम् नमो नमः। ताम् प्रोवाच महालक्ष्मीस्तामसीम् प्रमदोत्तमाम्। ददामि तव नामानि यानि कर्माणि तानि ते। महामाया महाकाली महामारी क्षुधा तृषा निद्रा तृष्णा चैकवीरा कालरात्रिर्दुरत्यया। इमानि तव नामानि प्रतिपाद्यानि कर्मभिः। एभिः कर्माणि ते ज्ञात्वा योधीते सोऽश्नुते सुखम्। तामित्युक्त्वा महालक्ष्मी स्वरूपमपरम् नृप। सत्त्वाख्येनातिशुद्धेन गुणेनेन्दुप्रभम् दधौ। अक्षमालाङ्कुशधरा वीणा पुस्तकधारिणी सा बभूव परा नारी नामान्यस्यै च सा ददौ। महाविद्या महावाणी भारती वाक्सरस्वती आर्या ब्राह्मी कामधेनुर्वेदगर्भा च धीश्वरी। अथोवाच महालक्ष्मीर्महाकालीम् सरस्वती। युवाम् जनयताम् देव्यौ मिथुने स्वानुरूपतः। इत्युक्त्वा ते महालक्ष्मीः ससर्ज मिथुनम् स्वयम्। हिरण्यगर्भौ रुचिरौ स्त्रीपुंसौ कमलासनौ। ब्रह्मन् विधे विरिञ्चेति धातरित्याहतम् नरम्। श्रीः पद्मे कमले लक्ष्मीत्याह माता च ताम् स्त्रियम्। महाकाली भारती च मिथुने सृजतः सह। एतयोरपि रूपाणि नामानि च वदामि ते। नीलकण्ठम् रक्तबाहुम् श्वेताङ्गम् चन्द्रशेखरम्। जनयामास पुरुषम् महाकाली सिताम् स्त्रियम्। स रुद्रः शङ्करस्थाणुः कपर्दी च त्रिलोचनः। त्रयी विद्या कामधेनुः सा स्त्री भाषाक्षरा स्वरा। सरस्वती स्त्रियम् गौरीम् कृष्णम् च पुरुषम् नृप। जनयामास नामानि तयोरपि वदामि ते। विष्णुः कृष्णो हृषीकेशो वासुदेवो जनार्दनः। उमा गौरी सती चण्डी सुन्दरी सुभगा शिवा। एवम् युवतयः सद्यः पुरुषत्वम् प्रपेदिरे। चक्षुष्मन्तोऽनुपश्यन्ति नेतरे तद्विदो जनाः। ब्रह्मणे प्रददौ पत्नीम् महालक्ष्मीर्नृपत्रयीम्। रुद्राय गौरीम् वरदाम् वासुदेवाय च श्रियम्। स्वरया सह सम्भूय विरिञ्चोण्डमजीजनत्। बिभेद भगवान् रुद्रस्तद्गौर्या सह वीर्यवान्। अण्डमध्ये प्रधानादिकार्यजातमभून् नृप। महाभूतात्मकम् सर्वम् जगत्स्थापरजङ्गमम्। उपोषपालयामास तल्लक्ष्म्या सह केशवः। सञ्जहार जगत्सर्वम् सह गौर्या महेश्वरः। महालक्ष्मीर्महाराज सर्वसत्त्वमयीश्वरी। निराकारा च साकारा सैव नानाभिधानभृत्। नामान्तरैर्निरुप्यैषा नाम्ना नान्येन केनचित्। ॐ ऋषिरुवाच। ॐ त्रिगुणा तामसी देवी सात्वकीया त्रिधोदिता। सा शर्वा चण्डिका दुर्गा भद्रा भगवतीर्यते। योगनिद्रा हरेरुक्ता महाकाली तमोगुणा। मधुकैटवनाशार्थम् या तुष्टावाम्बुजासनः। दशवक्त्रा दशभुजा दशपादाञ्जनप्रभा। विशालया राजमाना त्रिंशल्लोचनमालया। स्फुरद्दशनदंष्ट्रा सा भीमरूपा विभूमिप। रूपसौभाग्यकान्तीनाम् सा प्रतिष्ठा महाश्रियः। खड्गबाणगदाशूलचक्रशङ्खमुषुण्डिभृत्। परिघम् कार्मुकम् शीर्ष्णम् निश्योतद्रुधिरम् दधौ। एषा सा वैष्णवी माया महाकाली दुरत्यया। आराधिता वशीकुर्यात् पूजा कर्तुश्चराचरम्। सर्वदेव शरीरेभ्यो याविर्भूतामितप्रभा। त्रिगुणा सा महालक्ष्मी साक्षान्महिषमर्दिनी। श्वेतानना नीलभुजा सुश्वेतस्तनमण्डला। रक्तमध्या रक्तपादा नीलजङ्घोरुन्मदा। सुचित्रजगनाचित्रमाल्याम्बरविभूषणा। चित्रानुलेपना कान्तिरूपसौभाग्यशालिनी। अष्टादशभुजा पूज्या सा सहस्रभुजा सती। आयुधान्यत्र वक्ष्यन्ते दक्षिणाधः करक्रमात्। अक्षमालादकमलम् बाणोऽसिः कुलिशम् गदा। चक्रम् त्रिशूलम् परशुः शङ्खो घण्टा च पाशकः। शक्तिर्दण्डश्चर्म चापम् पानपात्रम् कमण्डलुः। अलङ्कृतभुजामेभिरायुधैः कमलासनाम्। सर्वदेवमयीमीशाम् महालक्ष्मीमिमाम् नृप। पूजयेत् सर्वलोकानाम् सदेवानाम् प्रभुर्भवेत्। गौरी देहात् समुद्भूता या सत्त्वैकगुणाश्रया। साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिबर्हिणी। दधौ राष्ट्रभुजा बाणमुसले शूलचक्रभृत्। शङ्खम् घण्टाम् लाङ्गलम् च कार्मुकम् वसुधाधिप। एषा सम्पूजिता भक्त्या सर्वज्ञत्वम् प्रयच्छति। निशुम्भमथिनी देवी शुम्भासुरनिबर्हिणी। इत्युक्तानि स्वरूपाणि मूर्तीनाम् तव पार्थिव। उपासनम् जगन्मातुः पृथगासाम् निशामय। महालक्ष्मीर्यदा पूज्या महाकाली सरस्वती। दक्षिणोत्तरयोः पूज्ये पृष्ठतो मिथुनत्रयम्। विरिञ्चस्वरया मध्ये रुद्रो गौर्या च दक्षिणे। वामे लक्ष्म्या ऋषिकेशः पुरतो देवतात्रयम्। अष्टादशभुजा मध्ये वामे चास्या दशानना। दक्षिणेष्टभुजा लक्ष्मीर्महतीति समर्चयेत्। अष्टादशभुजा दैषा यदा पूज्या नराधिप। दशानना चाष्टभुजा दक्षिणोत्तरयोस्तदा। कालमृत्यू च सम्पूज्यो सर्वारिष्टप्रशान्तये। यदा चाष्टभुजा पूज्या शुम्भासुरनिबर्हिणी। नवास्या शक्तयः पूज्यास्तदा रुद्रविनायकौ। नमो देव्या इति स्तोत्रैर्महालक्ष्मीम् समर्चयेत्। अवतारत्रयार्चायाम् स्तोत्रमन्त्रास्तदाश्रयाः। अष्टादशभुजा चैषा पूज्या महिषमर्दिनी। महालक्ष्मीर्महाकाली सैव प्रोक्ता सरस्वती। ईश्वरी पुण्यपापानाम् सर्वलोकमहेश्वरी। महिषान्तकरी येन पूजिता सा जगत्प्रभुः। पूजयेज्जगताम् धात्रीम् चण्डिकाम् भक्तवत्सलाम्। अर्घ्यादिभिरलङ्कारैर्गन्धपुष्पैस्तथाक्षतैः। धूपैर्दीपैश्च नैवेद्यैर्नानाभक्ष्यसमन्वितैः। रुधिराक्तेन बलिना मांसेन सुरया नृप। बलिमांसादिपूजेयम् विप्रपद्यामयेदिता। तेषाम् किल सुरामांसैर्नोक्ता पूजा नृप क्वचित्। प्रणामाचमनीयेन चन्दनेन सुगन्धिना। सकर्पूरैश्च ताम्बूलैर्भक्तिभावसमन्वितैः। वामभागे कृतो देव्याश्छिन्नशीर्षम् महासुरम्। पूजयेन्महिषम् येन प्राप्तम् सायुज्यमीशया। दक्षिणे पुरतः सिंहम् समग्रम् धर्ममीश्वरम्। वाहनम् पूजयेद्देव्या धृतम् येन चराचरम्। कुर्याच्च स्तवनम् धीमांस्तस्या एकाग्रमानसः। ततः कृताञ्जलिर्भूत्वा स्तुवीतचरितैरिमैः। एकेन वा मध्यमेन नैकेनेतरयोरिह। चरितार्थम् तु न जपेज्जपच्छिद्रमवाप्नुयात्। प्रदक्षिणा नमस्कारान् कृत्वा मूर्ध्नि कृताञ्जलिः। क्षमापयेज्जगद्धात्रीम् मुहुर्मुहुरतन्द्रितः। प्रतिश्लोकम् च जुहुयात् पायसम् तिरसर्पिषा। जुहुयात् स्तोत्रमन्त्रैर्वा चण्डिकायै शुभम् हविः। भूयो नाम पदैर्देवीम् पूजयेत् सुसमाहितः। प्रयतः प्राञ्जलिः प्रह्वः प्रणम्यारोप्यदात्मनि। सुचिरम् भावयेदीशाम् चण्डिकाम् तन्मयो भवेत्। एवम् यः पूजयेद्भक्त्या प्रत्यहम् परमेश्वरीम्। भुक्त्वा भोगान् यथा कामम् देवी सायुज्यमाप्नुयात्। यो न पूजयते नित्यम् चण्डिकाम् भक्तवत्सलाम्। भस्मीकृत्यास्य पुण्यानि निर्दहेत् परमेश्वरी। तस्मात् पूजय भूपाल सर्वलोकमहेश्वरी। यथोक्तेन विधानेन चण्डिकाम् सुखमाप्स्यसि। ऋषिरुवाच। ॐ नन्दा भगवती नाम या भविष्यति नन्दजा। स्तुता सा पूजिता भक्त्या वशीकुर्यात् जगत्त्रयम्। कनकोत्तमकान्तिः सा सुकान्तिकनकाम्बरा। देवी कनकवर्णाभा कनकोत्तमभूषणा। कमलाङ्कुशपाशाब्जैरलङ्कृतचतुर्भुजा। इन्दिरा कमला लक्ष्मीः सा श्रीरुक्माम्बुजासना। या रक्तदन्तिका नाम देवी प्रोक्ता मया नघ। तस्याः स्वरूपम् वक्ष्यामि शृणु सर्वभयावहम्। रक्ताम्बरा रक्तवर्णा रक्तसर्वाङ्गभूषणा। रक्तायुधा रक्तनेत्रा रक्तकेशातिभीषणा। रक्ततीक्ष्णनखा रक्तदशना रक्तदन्तिका। पतिं नारी भानुरक्ता देवी भक्तम् भजेज्जनम्। वसुधेव विशाला सा सुमेरुयुगलस्तनी। दीर्घौ लम्बावति स्थूलौ तावतीव मनोहरौ। कर्कशावति कान्तौ तौ सर्वानन्दपयोनिधि। भक्तान् सम्पादयेद्देवी सर्वकामदुघौ स्तनौ। खड्गम् पात्रम् च मुसलम् लाङ्गलम् च बिभर्ति सा। आख्याता रक्तचामुण्डा देवी योगेश्वरीति च। अनया व्याप्तमखिलम् जगत्स्थावरजङ्गमम्। इमाम् यः पूजयेद्भक्त्या स व्याप्नोति चराचरम्। भुक्त्वा भोगान् यथा कामम् देवी सायुज्यमाप्नुयात्। अधीतेय इमम् नित्यम् रक्तदन्त्या वपुस्तवम्। तं सा परिचरेद्देवी पतिम् प्रियमिवाङ्गना। शाकम्भरी नीलवर्णा नीलोत्पलविलोचना। गम्भीरनाभिस्त्रिवली विभूषिततनूदरी। सुकर्कशसमोत्तुङ्गवृत्तपीनघनस्तनी। मुष्टिम् शिलीमुखा पूर्णम् कमलम् कमलालया। पुष्पपल्लवमूलादिफलाढ्यम् शाकसञ्चयम्। काम्यानन्तरसैर्युक्तम् क्षुत्तृन्मृत्युभयावहम्। कार्मुकम् च स्फुरत्कान्ति बिभ्रती परमेश्वरी। शाकम्भरी शताक्षी सा सैव दुर्गा प्रकीर्तिता। विशोका दुष्टदमनी शमनी दुरितापदाम्। उमा गौरी सती चण्डी कालिका सा च पार्वती। शाकम्भरीम् सुवन् ध्यायन् जपन् सम्पूजयन् नमन्। अक्षय्यमश्नुते शीघ्रमन्नपानामृतम् फलम्। भीमापि नीलवर्णा सा दंष्ट्रादशनभासुरा। विशाललोचना नारी वृत्तपीनपयोधरा। चन्द्रहासम् च डमरुम् शिरः पात्रम् च बिभ्रती। एकवीरा कालरात्रिः सैवोक्ता कामदा स्तुता। तेजोमण्डलदुर्धर्षा भ्रामरी चित्रकान्तिभृत्। चित्रानुलेपना देवी चित्राभरणभूषिता। चित्रभ्रमरपाणिः सा महामारीति गीयते। इत्येतामूर्तयो देव्या याख्याता वसुधाधिप। जगन्मातुश्चण्डिकायाः कीर्तिताः कामधेनवः। इदम् रहस्यम् परमम् न वाच्यम् कस्यचित् त्वया। व्याख्यानम् दिव्यमूर्तीनामभीष्टफलदायकम्। तस्मात् सर्वप्रयत्नेन देवीम् जप निरन्तरम्। सप्तजन्मार्जितैर्घोरैर्ब्रह्महत्यासमैरपि। पाठमात्रेण मन्त्राणाम् मुच्यते सर्वकिल्बिषैः। देव्या ध्यानम् मया ख्यातम् गुह्यात् गुह्यतरम् महत्। तस्मात् सर्वप्रयत्नेन सर्वकामफलप्रदम्। एतस्यास्त्वम् प्रसादेन सर्वमान्यो भविष्यसि। सर्वरूपमयी देवी सर्वम् देवीमयम् जगत्। अतोऽहम् विश्वरूपाम् ताम् नमामि परमेश्वरी। अपराधसहस्राणि क्रियन्ते हर्निशम् मया। दासोऽयमिति माम् मत्वा क्षमस्व परमेश्वरी। आवाहनम् न जानामि विसर्जनम्। पूजाम् चैव न जानामि क्षम्यताम् परमेश्वरी। मन्त्रहीनम् क्रियाहीनम् भक्तिहीनम् सुरेश्वरी। यत्पूजितम् मया देवि परिपूर्णम् ततस्तु मे। अपराधशतम् कृत्वा जगदम्बेति चोच्चरेत्। याम् गतिम् समवाप्नोति न ताम् ब्रह्मादयः सुराः। सापराधोऽस्ति शरणम् प्राप्तस्त्वाम् जगदम्बिके। इदानीमनुकम्प्योऽहम् यथेच्छसि तथा कुरु। अज्ञानाद्विस्मृतेर्भ्रान्त्या यन्यूनमधिकम् कृतम्। तत्सर्वम् क्षम्यताम् देवि प्रसीद परमेश्वरी। कामेश्वरि जगन्मातः सच्चिदानन्दविग्रहे। गृहाणार्चामि माम् प्रीत्या प्रसीद परमेश्वरी। गुह्यातिगुह्यगोप्त्री त्वम् गृहाणास्मत्कृतम् जपम्। सिद्धिर्भवतु मे देवि त्वत्प्रसादात् सुरेश्वरी। श्रीदुर्गार्पणमस्तु।